नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कलिदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवधातारम् अनुचारं शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरार्तात् अवदक्षिणातात् अवचोर्ध्वार्तात् अवाधरार्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वानन्दमयो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दावितयोऽसि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि त्वं न्यामयो विद्यामयोऽसि नित्यं सर्वजगदिदं त्वं जायते सर्वं जगदिदं तत्त्वस्यस्ति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो ननो निनो नमः त्वं चत्वारि वाक्प्रधारी त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनस्ध्यायति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास् ब्रह्मभूस्वरम गणादि पूर्व उच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतरम् अर्धेनुलसितं तारेण रुद्रम् एततं मनुस्वरूपम् अकारो पूर्वरूपम् गकारो मध्यमरूपम् अनुस्वार शान्तरूपम् बिन्दुरुत्तररूपम् नादसन्धानं सहिता सन्धिः सैषा गणेश विद्या गणकर्षिः निःसृद्धायत्री छन्दः ओम गणपतिर्देवता ओम गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमंकुशधारिणं रथं च वरदं हस्ते बिभ्राहरं मूषकध्वजं रक्तलंबोदरं शूर्पकर्णकं रक्तवाससं रक्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकंकुलं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टान्तं प्रकृते पुरुषात्मकम् एवं ध्यायति यो नित्यं स योगी योगिनां वर नमो व्रातपते नमो प्रमथपते नमस्तेस्तु लंबोदराय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः।